ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंडः द्वात्रिंशोऽध्यायः ब्रह्म मोहिनी संवादः। श्री कृष्ण उवाच मोहिनी स्तवनेनैव कामस्तुष्टो बभूवः चकार शरसन्धानम् अन्तरिक्षे स्थितस्वयं मन्त्रपूतं महास्त्रं च चिक्षेप पितरं मुदा बभूव चञ्चलो ब्रह्मा कामास्त्रेण च कामुकः क्षणं निरीक्षणं चक्रे मोहिन्यास्ये पुनः पुनः ज्ञानं प्राप्य तदा धाता विराराम हरिं स्मरन् बुबोधे मनसा सर्वं चरितं मन्मतस्य च शशापतं सुतमपि विधाता क्रोधविह्वलः हे कामयौवनोन्मत्त मूढैश्वर्येण गर्वित भविता दर्पभङ्गस्ते गुरोर्मे हेलनादिति हतोद्यमो जगामाशो मन्मथो मधुना सह ब्रह्मण शापभीतश्च शुष्ककण्ठोष्टतालुकः इत्युवाच जगद्धाता मोहिनी मदनातुरा चतुर्वक्त्रं च पश्यन्तीं सस्मितं वक्रचक्षुषा ब्रह्मोवाच मातर्मोहिनी गच्छ त्वं निष्फलं कर्म चात्र ते मातर्मोहिनी गच्छ त्वं निष्फलं कर्म चात्र ते ज्ञातस्त्वाभिप्रायश्च नाहं योग्योऽस्य कर्मणः वेदे जुगुप्सितं कर्म तदेव कर्तुमक्षमः वेदकर्ता स्वयमहं व्यवस्थाकारको भवे अकीर्तिं वेदवक्तुश्च निन्द्यं च किमतः परम् उपस्थिता च यायोषेत् अत्याज्या रागेणामपि श्रुतौ श्रुतमिति त्याज्य सर्वदैव तपस्विनाम् अहो सर्वै परित्याज्य पुंश्चले च विशेषतः धनायु प्राणयशसा नशिनी दुःखदायिनी स्वकार्य तत्परा शश्वत् परकार्य विनाशिनी निष्ठुरा नवघातिभ्यः सर्वापद्बीजरूपिणी विद्युद्दीप्तिर्जले रेखा लोभान् मैत्री यथा भवेत् परद्रोहात्यथा सम्पत्कुलटा प्रेम तत्समम् सर्वेभ्यो हिंस्रजन्तुभ्यो विपद्बीजा सदैव हि यो विश्वसेत्तां सम्मूढो विपत्तस्य पदे पदे त्वं च रूपवति धन्या वञ्चिता कामुकैः सदा
योणां सम्पत्स्वरूपा च विषतुल्या तपस्विनां त्वमेवाप्सरसां श्रेष्ठा सर्वदा स्थिरयौवना तवैव कर्मयोग्यं च युवानं पश्य सुन्दरी त्वं विदग्धा च योषित्सु विदग्धान्वेषणं कुरु विदग्धाया विदग्धेन संगमो गुणवान् भवेत् जरातुरोहं वृद्धश्च तपस्वी वैष्णवो द्विजः अस्वतंत्र पराधीनः कारति पुंश्चलेषु मे अयेवत्ते गच्छ शीघ्रं विहाय पितरं च माम् नात्राहं च जगत्स्रष्टा तस्मात् तव पिता सदा मन्मतं चन्द्रमित्रं च जयन्तं नलकुबरम् स्वर्वैद्यौ चन्द्रतनयं दिते पुत्रांश्च सुन्दरान् कामशास्त्रेषु निष्णातान् रतिकर्म विशारदान् या मां यासि हि तां त्यक्त्वा सा विदग्धा च कामुकी सदा संभोगविषये त्रयं प्रार्थयते पुमान् स्त्री चेत् प्रायति पुरुषम् स्त्री चेत् प्रयाति पुरुषम् विपरीतं विडम्बनम् सर्वेषां चैव रत्नानां स्त्रीरत्नं दुर्लभं परम् स्वयं प्रार्थयते स्वामी न तु स्वामीनमेव च योषिज्जातिशुद्धिक्ताश्च स्वयं या समुपस्थिताः भवेद्दूरं स्वल्पमूल्यं रत्नं स्वयमुपस्थितं नित्यं पुमान् स्त्रियं याति स्त्री वा याति च न प्रियम् लोकाचारेषु वेदेषु न स्त्री याति परप्रियम् स्ववस्तु भुङ्क्ते यः काले शास्त्रोक्तविधिपूर्वकम् सपूज्यो न भवेत् पूज्य यद्रति परवस्तुषु कस्य शत्रुरबले निशामय जगत्त्रये स्वेन्द्रिया शत्रवः सर्वे शत्रुताय निमित्ततः वेदोक्ताचरणे सर्वम् मित्रं च जगतां जगत् कृते वेदविरुद्धे च मित्रं शत्रुर्भवेद्ध्रुवम् वेदोक्तं कृतवन्तं च हरिस्तुष्टो दिवानिशम् हरौ तुष्टे जगत्तुष्टं तस्मिन् रुष्टे भवो रिपुः कुत्रास्ति कुलटा जातिः साध्वी जातिश्च कुत्र वा स्वकीयाचरणात् सर्वं भवे भवति कर्मणः त्रिजाति प्रकृतेरंशा नारायण विनिर्मिता दुःशीला पुंश्चली निन्द्या सुशीला च पतिव्रता पतिव्रतास्तु त्रिविधाः
पुंशलेषु च योषितः तासामेवं विधा नास्ति स्वयं याति परप्रियं त्रिजातीनां च मध्ये च कास्त्येवं कुलकज्जला भवेरत्यै स्वयं दृष्ट्वा वेषं कृत्वा प्रयाति तं शोभिता यदि पश्यन्ति भक्ष्यद्रव्यमसाध्यकम् वैकुल्यान्न हि तत्साध्यं सामान्यमेव केवलम् इत्येवमुक्त्वा जगतां विधाता विरराम च वक्तुं समुद्यता सा च कोपप्रस्फुरिता धरा मोहिन्युवाच ज्ञातं सर्वं जगद्दातश्चरितं तव साम्प्रतम् त्वया निबोधितानि तेर्मनो मेन स्थिरं भवेत् पूतं त्वयि विशिष्टं च यावद्दृष्टक्षणे भवान् त्वद्वक्त्रदृष्टिमात्रेण सर्वे जाराश्च विस्मृताः देहं कामाग्निना दग्धं यदा त्यक्तुं समुद्यता निशेषेध च मां रम्भा प्रददौ मन्त्रमीदृशम् तदा कामः सहायेन त्वत्समीपं समागता समधुस्तव शापेन सज्जगामहतोद्यमः अहो गन्तुमशक्ताहं त्वया यद्यपि भर्त्सिता सर्वाङ्गेष्वेव मे जाड्यं बभूव साम्प्रतं विभो कृपां कुरु कृपासिन्धो न मां हन्तुं त्वमर्हसि तवाश्लेषणमात्रेण विज्वराहं सुनिश्चितं त्वमेव जगतां धाता कुलटाहं च कर्मणा सन्तो गर्वं न कुर्वन्ति कर्मसाध्याश्च जीविनः कश्चित् प्रयाति यानेन वहन्ति तं च केचन करं गृह्णाति नृपतिः कर्मणा दधति प्रजाः कश्चित् सिंहासनस्थश्च नृपमात्रश्च कश्चन कर्मणा वाहका केचित् केचित् वाहनपालकाः सुकरी जठरं कश्चिन् सम्प्रयाति स्वकर्मणा कश्चिच्चाश्च जठरं तव पुत्राश्च केचन केचित् कृत्वा हरेर्भक्तिं कर्मणा तस्य पार्षदाः केचिद्भवन्ति कृमयो विष्टायां दैवदोषतः स्वर्गं प्रयान्ति राजेन्द्राः केचिच्च स्वस्वकर्मणा केचित् प्रयान्ति नरकम् विन्मूत्रे तत्र पच्यते कर्मणा कश्चिद् इन्द्रेन्द्रः सुराणां प्रवर स्वयं केचित् सुरा नरा केचित् केचिच्च क्षुद्रजन्तवः केचिच्च कर्मणा विप्रा
स्वर्णश्रेष्ठा महीतले केचित् भोपा वैश्यशूद्राः केचिच्च म्लेच्छ जातयः केचित् स्वकर्मणा प्राज्ञा ज्ञानेन सर्वदर्शिनः केचिन्मूर्खा केचिदन्धाः स्वाङ्गहीनाश्च केचन केचिच्चास्त्रं बोधयन्ति वैश्यवर्गान् स्वकर्मणा केचित् पठन्ति सर्वार्थं जानन्ति गुरुवक्त्रतः भवन्ति कर्मणा केचिद्देहस्थावर जङ्गमे तपस्वी नवघति च त्वं च ब्रह्मा च कर्मणा काचित् स्वकर्मणा साध्वी पूज्येह च परत्र च काचिद्वेष्य तदाहारं भुङ्क्ते कृत्वाङ्गविक्रयम् सर्वेष्याहं सुरपुरे सुरभोग्या सुपूजिता एषामालिङ्गनेनैव कर्मणां खण्डनं भवेत् मनःस्वभावबीजं च स्वभावकर्मबीजकः तत्कर्मफलबीजं च सर्वेषां जनको हरिः फलं ददाति नियतं कर्मद्वारा विभुः स्वयं सर्वेभ्यो बलवान् नित्यं कर्मरूपी जनार्दनः कुतो हेतोर्निन्दाहम् कुतो हेतोर्निन्दिताहं त्वयैव भर्त्सिता कथम् जगत्स्रष्टुरीश्वरस्य पादाब्जं द्रष्टुमागता स्वप्ने यस्य पदद्वन्द्वं न हि पश्यन्ति योगिनः तमेश्वरं पतिं कर्तुम् इच्छया स्वयमागता गत्वा हि कस्यचित्स्थानम् अस्पृश्येह परत्र च कस्यचित् पादरजसा यशसा भान्ति योषितः इत्युक्त्वा मोहिनी शीघ्रं गत्वो वासः हरे पुरः स्वयं विधाता जगतां चकम्पे कुलटाभयात् सस्मिता वक्रनयनां कामभावं चकारः स्वाङ्गं च दर्शयामास कामबाणप्रपीडिता एतस्मिन्नन्तरे कामः सर्वज्ञ सर्वयोगवेत् आविर्भूय पञ्चबाणान् निचिक्षेप च ब्रह्मणि सम्मोहनं समुद्वेगं बीजस्तम्भितकारणम् उन्मत्तबीजं ज्वलदं शश्वच्चेतनहारकम् एतान् प्रक्षिप्य मदनोऽप्यन्तरिक्षस्थितः स्वयम् किङ्करान् प्रेषयामास सम्मोहाय पितुर्मुदा वसन्तं कोकिलालीश्च गन्धवातं मनोहरम् नियुज्याभ्यन्तरं गत्वा तद्विकारं चकारः पुंस्कोकिलकलं रावम् उवाच तत्समीपतः षट्पदसुन्दरं सूक्ष्मं
जुगुञ्जे पुरतस्थितः शश्वत्ववौ गन्धवहो मन्दोतिशीतलप्रिये सततं मुदितस्तत्र बभ्राम च मधुस्वयं पुलकाञ्चित सर्वाङ्गो बभूव जगतां विधिः ददर्श मोहिनी भावं प्रहस्य च पुनः पुनः अतीव वक्रनयना कामास्त्रहतचेतना विदाता बुभुधे सर्वं सर्वबन्धनिबन्धनम् नियन्तं न मनःशक्तः नियन्तुं न मनःशक्तः सस्मार श्रीहरिं भिया तुष्टाव मनसा कृष्णं शान्तं हृत्पङ्कजस्थितम् द्विभोजं मुरलीहस्तं हरिं पीताम्बरं परम् अतीव कमनीयं च किशोरं स्थिरयौवनं रत्नालङ्कारभूषाढ्यं सुस्मितं श्यामसुन्दरं ब्रह्मोवाच रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्तपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मे सङ्घसहिते योषिन्नक्रौघसङ्कुले रतिस्रोतः समायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रदेशाय मुक्तिद्वाराति विस्मृते बुद्ध्या तरण्या विज्ञानैरुद्धरास्मानत स्वयं स्वयं च त्वं कर्णधारः प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्ति विश्वेश विधयो हे विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके हे नाथ करुणा सिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय इत्युक्त्वा जगतां धाता विरराम सनातनः ध्यायं ध्यायं मत्पदाब्जं शश्वत्सस्मारमामिति ब्रह्मणा च कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् सैच्चैवाकर्ण्यविषये न निमग्नो भवेद् ध्रुवम् मम मायां विनिर्जित्य संज्ञानं लभते ध्रुवम् इह लोके भक्तियुक्तो मद्भक्त प्रवरो भवेत् इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे नारायण नारद संवादे ब्रह्ममोहिनी संवादे
द्वात्रिंशोऽध्यायः।